साक्षादक्षरपुरुषोत्तमः सर्वेभ्यः परमां शान्तिमानन्दं सुखमर्पयेत्। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। देहोऽयं साधनं मुक्तेर्न भोगमात्र साधनं दुर्लभो नश्वरश्चायं वारं वारं न लभ्यते। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। लौकिको व्यवहारस्तु देह निर्वाह हेतुकः नैव स परमं लक्ष्यमस्य मनुष्य जन्मनः। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। नाशाय सर्वदोषाणां ब्रह्मस्थितेरवाप्तये कर्तुं भगवतो भक्तिमस्य देहस्य लम्बनम्। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। सर्वमिदं हि सत्सङ्गालभ्यते निश्चितं जनैः अतः सदैव सत्सङ्गः करणीयो मुमुक्षुभिः। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। सत्सङ्गस्थापितस्तस्मात् दिव्योऽयं परब्रह्मणा स्वामिनारायणेनेह साक्षादेवावतीर्य च। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। सत्सङ्गस्यास्य विज्ञानं मुमुक्षूणां भवेदिति शास्त्रं सत्सङ्गदीक्षेति सुभाषयात् विरच्यते। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। सत्यस्य स्वात्मनः सङ्गः सत्यस्य परमात्मनः सत्यस्य च गुरोः सङ्गः सच्छास्त्राणां तथैव च। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। विज्ञातव्यमिदं सत्यं सत्सङ्गस्य हि लक्षणम् कुर्वन्नेवं विधं दिव्यं सत्सङ्गं स्यात् सुखी जनः। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। दीक्षेति दृढसङ्कल्पः सश्रद्धं निश्चयोचलः सम्यक् समर्पणं प्रीत्या निष्ठाव्रतं दृढाश्रयः। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। शास्त्रेऽस्मिन् ज्ञापिता स्पष्टमानोपासन पद्धतिः परमात्मा परब्रह्म सहजानन्द दर्शिता। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। सत्सङ्गाधिकृतः सर्वे सर्वे सुखाधिकारिणः सर्वेर्हा ब्रह्म विद्यायां नार्यश्चैव नरास्तथा। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। नैव न्यूनाधिकत्वं स्यात् सत्सङ्गे लिङ्गभेदतः स्वस्वमर्यादया सर्वे भक्त्या मुक्तिं समाप्नुयुः। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। सर्ववर्णगताः सर्वा नार्यः सर्वे नरास्तथा सत्सङ्गे ब्रह्म विद्यायां मोक्षे सदाधिकारिणः। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। न न्यूनाधिकता कार्या वर्णाधारेण कर्हिचित् त्यक्त्वा स्ववर्णमानं च सेवा कार्या मिथः समैः। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। जात्या नैव महान् कोऽपि नैव न्यूनस्तथा यतः जात्या क्लेशो न कर्तव्यः सुखं सत्सङ्गमाचरेत्। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। सर्वेऽधिकारिणो मोक्षे गृहिणस्त्यागिनोऽपि च न न्यूनाधिकता तत्र सर्वे भक्ता यतः प्रभोः। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। स्वामिनारायणेनन्यदृढपरमभक्तये गृहीत्वाश्रय दीक्षाया मन्त्रं सत्सङ्गमाप्नुयात्। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। आश्रय दीक्षा मन्त्रश्चैवं विदः। धन्योऽस्मि पूर्णकामोऽस्मि निष्पापो निर्भयः सुखी अक्षर गुरु योगेन स्वामिनारायणाश्रयात्। ॐ स्वामिनारायणाय अक्षर पुरुषोत्तमाय स्वाहा। आश्रयेत् सहजानन्दं हरिं ब्रह्माक्षरं तथा। गुणातीतं गुरुं प्रीत्या मुमुक्षु स्वात्ममुक्तये। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। काष्ठजां द्विगुणां मालां कण्ठे सदैव धारयेत्। सत्सङ्गं हि समाश्रित्य सत्सङ्गनियमास्तथा। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। गुरुं ब्रह्मस्वरूपं तु विना न सम्भवेत् भवे। तत्त्वतो ब्रह्म विद्याया साक्षात्कारो हि जीवने। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। नोत्तमो निर्विकल्पश्च निश्चयः परमात्मनः। न स्वात्म ब्रह्म भावोऽपि ब्रह्माक्षरं गुरुं विना। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। नैवापि तत्त्वतो भक्ति परमानन्द प्रापणम्। नापि त्रिविध तापानां नाशो ब्रह्म गुरुं विना। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। अतः समाश्रये नित्यं प्रत्यक्षमक्षरं गुरुं सर्वसिद्धिकरं दिव्यं परमात्मानुभावकम्। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। सर्वं दुर्व्यसनं त्याज्यं सर्वैः सत्सङ्गिभिः सदा। अनेकरोगदुःखानां कारणं व्यसनं यतः। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। सुराभङ्गातमालादि यद्यद् भवेद्दिमादकं तद्भक्षयेत् धूम्रपानमपि त्यजेत्। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। परित्याज्यं सदा द्यूतं सर्वैः सर्वप्रकारकं त्यक्तव्यो व्यभिचारश्च नारीभिः पुरुषैस्तथा। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। मांसं मत्स्यं तथाण्डानि भक्षयेयुर्न कर्हिचित्। पलाण्डुं लशुनं हिङ्गुन च सत्सङ्गिनो जनाः। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। पातव्यं गालितं पेयं जलं दुग्धादिकं तथा खाद्यं पानमशुद्धं यद्गृह्णीयाद् वस्तु तन्नहि। ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा। चौर्यं न कर्हिचित् कार्यं सत्सङ्गमाश्रिते जनैः धर्मार्थमपि नो कार्यम्।